शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्न उपशान्तये। प्राणानायम्या ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् करिष्यमाणस्य कर्मणः अविघ्नेन परिसमाप्त्यर्थम् आदौ महागणपतिपूजाम् करिष्ये। उपस्पृश्य आब्रह्मलोकात् आशेषात् आलोकालोकपर्वतात् ये वसन्ति द्विजादेवाः तेभ्यो नित्यम् नमो नमः। आसनपूजा आसनमन्त्रस्य पृथिव्या मेरुपृष्ठऋषिः सुतलम् छन्दः श्रीकूर्मो देवता। पृथ्वीत्वया धृता लोका देवि त्वम् विष्णुना धृता त्वम् च धारय माम् देवी पवित्रम् कुरु चासनम्। घण्टापूजा आगमार्थन्तु देवानाम् गमनार्थन्तु रक्षसाम् घण्टारवम् करोम्यादौ देवताह्वानलाञ्छनम्। विघ्नेश्वरपूजा ॐ गणानाम् त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत नः शृण्वन्नोतिभिः श्रीदसादनम्। अस्मिन् हरिद्राबिम्बे महागणपतिम् ध्यायामि आवाहयामि आसनम् समर्पयामि अर्घ्यम् समर्पयामि पाद्यम् समर्पयामि आचमनीयम् समर्पयामि वस्त्रम् समर्पयामि उपवीतम् समर्पयामि गन्धान् धारयामि पुष्पमालाम् समर्पयामि पुष्पैः पूजयामि। ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्धपूर्वजाय नमः हरिद्रामहागणपतये नमः। नानाविध परिमल पत्रपुष्पाणि समर्पयामि। महागणपतये नमः धूपमाग्रापयामि दीपम् दर्शयामि कदलीफलम् निवेदयामि ताम्बूलम् समर्पयामि कर्पूरनीराजनम् दर्शयामि समस्त राजोपचारपूजाम् समर्पयामि। प्रार्थना सर्वविघ्नहरम् देवम् सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारम् वन्देऽहम् गणनायकम्। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा अविघ्नम् कुरु मे देव सर्वकार्येषु सर्वदा। महागणपतये नमः। प्रार्थनान् समर्पयामि। प्राणानायम्य सङ्कल्पः शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्टिसंवत्सराणाम् मध्ये नाम संवत्सरे
अयने ऋतौ मासे पक्षे शुभतिथौ वासरयुक्तायां नक्षत्रयुक्तायां शुभयोग शुभकरण सकल विशेषेण विशिष्टायामस्यां शुभतिथौ ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् अस्माकं सहकुटुम्बानां क्षेमस्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थम् धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् समस्त मङ्गलावाप्त्यर्थम् धनकनक वस्तुवाहन लक्ष्मीकटाक्षसिद्ध्यर्थम् अष्टैश्वर्यसमृद्ध्यर्थम् कुबेरसम्पदाप्त्यर्थम् समस्त दुरितोपशान्त्यर्थम् वरलक्ष्मीप्रसादसिद्ध्यर्थम् यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूजां करिष्ये। उपस्पृश्य अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे। विघ्नेश्वरं यथास्थानं प्रतिष्ठापयामि। शोभनार्थे क्षेमाय पुनरागमनाय च। कलशपूजा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौदु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदः अथ यजुर्वेदः सामवेदोऽपि अथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बु समाश्रिताः आयान्तु देवी पूजार्थम् दुरितक्षयकारकाः। आत्मपूजा देवो देवालयः प्रोक्तो जीवो देवः सनातनः यदेतज्ञाननिर्माल्यम् सोऽहं भावेन पूरयेत्। पीठपूजा ॐ सकलगुणात्म शक्तियुक्ताय योगपीठात्मने नमः। आधारशक्त्यै नमः। मूलप्रकृत्यै नमः। आदिवराहाय नमः। आदिकूर्माय नमः। अनन्ताय नमः। पृथिव्यै नमः। आदित्यादिनवग्रहदेवताभ्यो नमः। दशदिक्पालकेभ्यो नमः। गुरुध्यानम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्राणप्रतिष्ठा ॐ अस्य श्री प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः ऋग्यजुः सामाथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिः परा देवता। आं बीजम् ह्रीं शक्तिः क्रों कीलकम् आं अङ्गुष्ठाभ्याम् नमः। ह्रीं तर्जनीभ्याम् नमः। क्रों मध्यमाभ्याम् नमः। आं अनामिकाभ्याम् नमः। ह्रीं कनिष्ठिकाभ्याम् नमः। क्रों करतलकरपृष्ठाभ्याम् नमः। आं हृदयाय नमः। ह्रीं शिरसे स्वाहा। क्रों शिखायै वषडे। आं कवचाय हुं। ह्रीं नेत्रत्रयाय वौषडे। क्रों अस्त्राय फडे। भूर्भुवः सुवरोमिदिग्बन्धः। ध्यानम् रक्ताम्बोधिस्थबोधोल्लसतरुणसरोजाधिरूढाकराब्जैः पाशं कोदण्डमिक्षोद्भवमणिगुणमप्यङ्कुशं पञ्चबाणान् बिभ्राणासृक्कपालं त्रिनयनलसितापीनवक्षोरुहाढ्या
देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः परार्णः आं ह्रीं क्रों क्रों ह्रीं आं यरलवशषसो हंसः सोऽहं सोऽहं हंसः अस्यां मूर्तौ जीवस्तिष्ठतु अस्यां मूर्तौ सर्वेन्द्रियाणि मनस्त्वच्चक्षुः श्रोत्रजिह्वाघ्राणाः वाक्पाणिपादवायुवस्ताख्यानि प्राणापानव्यानोदानसमानाश्च इहागत्य सुखं चिरं तिष्ठन्तु स्वाहा असूयीते पुनरस्मादुचक्षुः पुनः प्राणविहनो देहि भोगम् जोक्पश्येम सूर्यमुच्चरन्तमनुमते मृडयान स्वस्ति आवाहिता भव स्थापिता भव सन्निहिता भव सन्निरुद्धा भव अवकुण्ठिता भव सुप्रीता भव सुप्रसन्ना भव सुमुखी भव वरदा भव प्रसीद प्रसीद देवी सर्वजगन्माते यावत् पूजावसानकम् तावत् त्वम् प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिं कुरु। प्राणप्रतिष्ठाकाले मधुवर्गम् निवेदयामि पद्मासनाम् पद्मकराम् पद्ममाला विभूषिताम् क्षीरसागरसम्भूताम् क्षीरवर्णसमप्रभाम् क्षीरवर्णसमम् वस्त्रम् दधानाम् हरिवल्लभाम् भावये भक्तियोगेन कलशेऽस्मिन् मनोहरे वरलक्ष्मी नमः अस्मिन् कुम्भे वरलक्ष्मीम् ध्यायामि बालभानुप्रतीकाशे पूर्णचन्द्रनिभानने सूत्रेऽस्मिन् सुस्थिता भूत्वा प्रयच्छ बहुलान् वरान् इति माङ्गल्यसूत्रस्थापनम् सर्वमङ्गलमाङ्गल्ये विष्णुवक्षस्थलालये आवाहयामि देवी त्वाम् अभीष्टफलदा भव अस्मिन् कुम्भे वरलक्ष्मीम् आवाहयामि अनेकरत्नखचितम् क्षीरसागरसम्भवे स्वर्णसिंहासनम् देवी स्वीकुरुष्व हरिप्रिये वरलक्ष्मी नमः आसनम् समर्पयामि गङ्गादिसरिदानीतम् गन्धपुष्पसमन्वितम् पाद्यम् ददामि ते देवी प्रसीद परमेश्वरी वरलक्ष्मी नमः पाद्यम् समर्पयामि गङ्गानदी समानीतम् सुवर्णकलशस्थितम् गृहानर्घ्यम् मया दत्तम् पुत्रपौत्रफलप्रदे वरलक्ष्मी नमः अर्घ्यम् समर्पयामि प्रसन्नम् शीतलम् तोयम् प्रसन्नमुखपङ्कजे गृहानाचमनार्थाय गरुडध्वजवल्लभे वरलक्ष्मी नमः आचमनीयम् समर्पयामि महालक्ष्मी महादेवी मध्वाज्यदधि संयुतम् मधुपर्कम् गृहानेमम् मधुसूदनवल्लभे वरलक्ष्मी नमः मधुपर्कम् समर्पयामि पयोदधिकृतैर्युक्तम् शर्करा मधुसंयुतम् पञ्चामृतम् गृहानेदम् वरलक्ष्मी नमोऽस्तुते वरलक्ष्मी नमः पञ्चामृतम् समर्पयामि हेमकुम्भस्थितम् स्वच्छम् गङ्गादिसरिदाहृतम् स्नानार्थम् सलिलम् देवी गृह्यताम् सागरात्मजे वरलक्ष्मी नमः स्नानम् समर्पयामि दिव्याम्बरयुगम् सूक्ष्मम् कञ्चुकम् च मनोहरम् वरलक्ष्मी महादेवी गृहानेदम् मयार्पितम् वरलक्ष्मी नमः वस्त्रम् समर्पयामि माङ्गल्यमणिसंयुक्तम् मुक्ताविद्रुमसंयुतम् दत्तम् मङ्गलसूत्रम् च गृहाण हरिवल्लभे वरलक्ष्मी नमः कण्ठसूत्रम् समर्पयामि
रत्नताडङ्गकेयूर हारकङ्कणभूषिते भूषणानि महार्हाणि गृहाणकरुणानिधे वरलक्ष्मी नमः आभरणानि समर्पयामि कर्पूरचन्दनोपेतम् कस्तूरी कुङ्कुमान्वितम् सर्वगन्धम् गृहाणाद्य सर्वमङ्गलदायिनी वरलक्ष्मी नमः गन्धान् धारयामि शालिजातान् चन्द्रवर्णान् स्निग्धमौक्तिकसन्निभान् अक्षतान् देवि गृह्णीष्व पङ्कजाक्षस्य वल्लभे वरलक्ष्मी नमः अक्षतान् समर्पयामि मन्दारपारिजाताब्दैः केतक्युत्पलपाटलैः मल्लिकाजादिवकुलैः पुष्पैः स्वाम् पूजयाम्यहम् वरलक्ष्मी नमः पुष्पमालाम् समर्पयामि अङ्गपूजा वरलक्ष्मी नमः पादौ पूजयामि महालक्ष्मी नमः गुल्फौ पूजयामि इन्दिरायै नमः जङ्घे पूजयामि चण्डिकायै नमः जानुनी पूजयामि क्षीराब्धितनयायै नमः ऊरू पूजयामि पीताम्बरधारिण्यै नमः कटिम् पूजयामि सागरसम्भवायै नमः गुह्यम् पूजयामि नारायणप्रियायै नमः नाभिम् पूजयामि जगत्कुक्ष्यै नमः कुक्षिम् पूजयामि विश्वजनन्यै नमः वक्षः पूजयामि सुस्तन्यै नमः स्तनौ पूजयामि कम्बुकण्ठ्यै नमः कण्ठम् पूजयामि सुन्दर्यै नमः स्कन्धौ पूजयामि पद्महस्तायै नमः हस्तान् पूजयामि बहुप्रदायै नमः बाहून् पूजयामि चन्द्रवदनायै नमः वक्त्रम् पूजयामि चञ्चलायै नमः चुबुकम् पूजयामि बिम्बोष्ठ्यै नमः ओष्ठम् पूजयामि अनघायै नमः अधरम् पूजयामि सुकपोलायै नमः कपोलौ पूजयामि फलप्रदायै नमः फालम् पूजयामि नीलालकायै नमः अलकान् पूजयामि शिवायै नमः शिरः पूजयामि सर्वमङ्गलायै नमः सर्वाण्यङ्गानि पूजयामि अष्टोत्तरशतनामावलिः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभूत्यै नमः ॐ सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मय्यै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ आदित्यै नमः ॐ दित्यै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्तायै नमः ॐ
कामाक्षै नमः ॐ क्षीरोधसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्षै नमः ॐ पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधरायै नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहोदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ पुष्ट्यै नमः ॐ शिवायै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ तुष्ट्यै नमः ॐ दारिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करण्यै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धरायै नमः ॐ उदाराङ्गायै नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ स्त्रैणसौम्यायै नमः ॐ शुभप्रदायै नमः ॐ नृपवेश्मगदानन्दायै नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयायै नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोभद्रमवारिण्यै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ
ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ भुवनेश्वर्यै नमः ॐ वरलक्ष्म्यै नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि दशाङ्गम् कुक्कुलोपेतम् सुगन्धम् सुमनोहरम् आग्रयः सर्वदेवानाम् धूपोऽयम् प्रतिगृह्यता वरलक्ष्म्यै नमः धूपमाग्रापयामि साध्यम् त्रिवर्तिसंयुक्तम् वह्निना योजितम् मया दीपम् गृहाण देवेशि त्रैलोक्यतिमिरापहम् वरलक्ष्म्यै नमः दीपम् दर्शयामि घृतपक्वहविष्यान्नम् पायसम् च सुकर्गरम् नानाविधम् च नैवेद्यम् गृहाण हरिवल्लभे वरलक्ष्म्यै नमः नैवेद्यम् समर्पयामि गङ्गातोयम् समानीतम् सुवर्णकलशे स्थिते अर्घ्यम् गृहाण कल्याणि महादेवि नमोऽस्तु ते निवेदनानन्तरम् आचमनीयम् समर्पयामि एलालवङ्गकर्पूरम् सुगन्धम् सुरपूजितम् प्रीत्या गृहाण देवेशि ताम्बूलम् प्रतिगृह्यता वरलक्ष्म्यै नमः ताम्बूलम् समर्पयामि ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयम् वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः वरलक्ष्म्यै नमः कर्पूरनीराजनम् समर्पयामि नीराजनानन्तरम् आचमनीयम् समर्पयामि दिव्यरक्षान् धारयामि योपाम् पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वरलक्ष्म्यै नमः मन्त्रपुष्पम् समर्पयामि लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गदामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् नमोऽस्तु नालीकनिभाननायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु रत्नाकरसम्भवायै नमोऽस्तु लक्ष्मी जगदाम् जनन्यै वरलक्ष्म्यै नमः नमस्कारान् प्रार्थनाञ्च समर्पयामि दोरग्रन्थिपूजा कमलायै नमः प्रथमग्रन्थिम् पूजयामि रमायै नमः द्वितीयग्रन्थिम् पूजयामि लोकमात्रे नमः तृतीयग्रन्थिम् पूजयामि विश्वजनन्यै नमः चतुर्थग्रन्थिम् पूजयामि महालक्ष्म्यै नमः पञ्चमग्रन्थिम् पूजयामि क्षीराब्धितनयायै नमः
षष्ठग्रन्थिम् पूजयामि विश्वसाक्षिण्यै नमः सप्तमग्रन्थिम् पूजयामि चन्द्रसहोदर्यै नमः अष्टमग्रन्थिम् पूजयामि हरिवल्लभायै नमः नवमग्रन्थिम् पूजयामि सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशिनी दोरकम् प्रतिगृह्णामि सुप्रीता भव सर्वदा इति दोरकम् हस्तेन गृहीत्वा नवतन्तु समायुक्तम् नवग्रन्थिसमन्वितम् बध्नीयाम् दक्षिणे हस्ते दोरकम् हरिवल्लभे इति दोरकम् बध्नीयात् गोक्षीरेण युधम् देवी गन्धपुष्पसमन्वितम् अर्घ्यम् गृहाण वरदे वरलक्ष्मि नमोऽस्तु ते वरलक्ष्मी नमः क्षीरार्घ्यम् समर्पयामि।